मुत्पाट्यरावणः एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः वेगेना वेगवान् अविचारय सुपर्णमिव दात्मानम् मेले षष्ठि तस्मिन् प्रवगसाधूरे प्लवमाने हनुमति इक्ष्वाकुकुलमानादि चिन्तयामाससागरः

या दातव्यमिहान्तरे भूयञ्चोत्र गतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुरालम्बे जगाम विमलेम्बरे ततो देवासरमर्शय अब्रुवन् सूर्यसङ्कासां सुरसां नागमातरम् अयम् मातात्मज श्रीमान् प्लवते सागरोपरि हनुमान् नाम तस्य त्वम् मुहूर्तम् विघ्नमाचर राक्षसंरूपमासाय सुगोरम् पर्वतोपमम्

छाया <laughs>